ब्रह्मणा चोदितो ब्रह्मन् गुणाख्याने गुणस्य च यस्मै यस्मै यथा प्राह नारदो देवदर्शनः एतद्वेदितुमिच्छामि तत्त्वं वेदविदां वर हरेरद्भुतवीर्यस्य कथा लोकसुमङ्गलाः कथयस्व महाभाग यथाहमखिलात्मनि कृष्णे निविश्य निस्सङ्गं मनस्त्यक्षे कलेवरं शृण्वतः श्रद्धया नित्यं गृणतश्च स्वचेष्टितं कालेन नातिदीर्घेण भगवान् विशते हृदि प्रविष्टः कर्णरन्ध्रेण स्वानां भावसरोरुहं धुनोति शमलं कृष्णः सलिलस्य यथा शरत् धौतात्मा पुरुषः कृष्णपादमूलं न मुञ्चति मुक्तसर्वपरिक्लेशः पान्थः स्वशरणं यथा यदधातु मतो ब्रह्मन् देहारम्भोऽस्य धातुभिः यदृच्छया हेतुना वा भवन्तो जानते यथा आसीद् यदुदरात् पद्मं लोकसंस्थानलक्षणं यावानयं वै पुरुष इयत्तावयवैः पृथक् तावानसाविति प्रोक्तः संस्थावयववानिव अजः सृजति भूतानि भूतात्मा यदनुग्रहात् ददृशेयेन तद्रूपं नाभिपद्मसमुद्भवः स चापि यत्र पुरुषो विश्वस्थित्युद्भवाप्ययः मुक्त्वात्ममायां मायेशः शेते सर्वगुहाशयः पुरुषावयवैर्लोकाः सपालाः पूर्वकल्पिताः लोकैरमुष्यावयवाः सपालैरिति शुश्रमो यावान् कल्पो विकल्पो वा यथा कालोन्मीयते भूतभव्यभवच्छब्द आयुर्मानं च यत्सतः कालस्यानुगतिर्यातु लक्ष्यतेऽण्वी बृहत्यपि यावत्यः कर्मगतयो यादृशीर्द्विजसत्तमो यस्मिन् कर्म समावायो यथा येनोपगृह्यते गुणानां गुणिनां चैव परिणाममभीप्सतां भूपातालककुब्योम ग्रहनक्षत्रभूभृतां सरित्समुद्रद्वीपानां सम्भवश्चैतदोकसां प्रमाणमण्डकोशस्य बाह्याभ्यन्तरभेदतः महतां चानुचरितं वर्णाश्रमविनिश्चयः युगानुयुगमानं च धर्मो यश्च युगे युगे अवतारानुचरितं यदाश्चर्यतमं हरेः नृणां साधारणो धर्मः सविशेषश्च यादृशः श्रेणीनां राजर्षीणां धर्मः कृच्छ्रेषु जीवतां तत्त्वानां परिसंख्यानं लक्षणं हेतुलक्षणं पुरुषाराधनविधिर्योगस्याध्यात्मिकस्य च योगेश्वरैश्वर्यगतिर्लिङ्गभङ्गस्तु योगिनां वेदोपवेदधर्माणाम् इतिहासपुराणयोः सम्प्लवः सर्वभूतानां विक्रमः प्रतिसङ्क्रमः इष्टापूरतस्य काम्यानां त्रिवर्गस्य च यो विधि यश्चानुशायिनां सर्गः पाखण्डस्य च सम्भवः आत्मनो बन्धमोक्षौ च व्यवस्थानं स्वरूपतः यथात्मतन्त्रो भगवान् विक्रीडत्यात्ममायया विसृज्य वा यथा मायामुदास्ते साक्षिवद्विभुः सर्वमेतच्च भगवन् पृच्छते मेनुपूर्वशः तत्त्वतोर्हस्त्युदाहर्तुं प्रपन्नायो महामुने अत्र प्रमाणं हि भवान् परमेष्ठी यथात्मभूः परे चेहानुतिष्ठन्ति पूर्वेषां पूर्वजैः कृतं न मे सवः परायन्ति ब्रह्मन्ननशनादमि पिबतोच्युतपीयूषमन्यत्र कुपिताद्विजात् सूत उवाच स उपामन्त्रितो राज्ञा कथायामिति सत्पतेः ब्रह्मरातो भृशं प्रीतो विष्णुरातेन संसदि प्राह भागवतं नाम पुराणं ब्रह्मसंहितं ब्रह्मणे भगवत्प्रोक्तं ब्रह्मकल्प उपागते यद्यत्परीक्ष्यदृषभः पाण्डूनामनुपृच्छति आनुपूर्व्येण तत्सर्वम् आख्यातुमुपचक्रमे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे प्रश्नविधिर्नामाष्टमोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। अथ नवमोऽध्यायः। श्रीशुक उवाच आत्ममायावृते राजन् परस्यानुभवात्मनः न घटेतार्थसम्बन्धः स्वप्नद्रष्टुरिवाञ्जसा बहुरूप एवाभाति मायया बहुरूपया रममाणो गुणेश्वस्या ममाहमिति मन्यते यर्हि वावमहिम्निस्वे परस्मिन् कालमाययोः रमेत कदसम्मोहस्त्यक्तबोधास्ते तदोभयम् आत्मतत्त्वविशुद्ध्यर्थं यदाह भगवान् ऋतं ब्रह्मणे दर्शयन् रूपमव्यलीकव्रताद्रितः स आदिदेवो जगतां परो गुरुः स्वधिष्ण्यमास्थाय सृक्षयैक्षत तां नाध्यगच्छदृशमत्र सम्मतां प्रपञ्चनिर्माणविधिर्यया भवेत् स चिन्तयन्त्यक्षरमेकदाम्भस्युपाश्रिणोद्विर्गदितं वचो विभुः स्पर्शेषु यत् षोडशमेकविंशं निष्किञ्चनानां नृपयद्धनं विदुः निशम्य तद्वक्त्रिदिदृक्षया दिशो विलोक्य तत्रान्यदपश्यमानः स्वधिष्ण्यमास्थाय विमृश्य तद्धितं तपस्यो
तमस्युपादिष्ट एवादधे मनः दिव्यं सहस्राब्दममोघदर्शनो जितानिलात्मा विजितो भयेन्द्रियः अतप्यतस्माखिललोकतापनं तपस्तपीयांस्तपतां समाहितः तस्मै स्वलोकं भगवान् सभाजितः सन्दर्शयामास परं न यत्परं व्यपेतसङ्क्लेशविमोहसाध्वसं स्वदृष्टवद्भिर्विबुधैरभिष्टुतं प्रवर्तते यत्र रजस्तमस्तयोः सत्त्वं च मिश्रं न च कालविक्रमः न यत्र माया किमुता परे हरे रनुव्रता यत्र सुरासुरारचिताः श्यामावदाताः शतपत्रलोचनाः विषङ्गवस्त्राः सुरचः सुपेशसः सर्वे चतुर्बाहव उन्मिषन्मणिप्रवेकनिष्काभरणासु वर्चसः प्रबालमैदुर्यमृडालवर्चसः परिस्फुरत्कुण्डलमौलिमालिनः भ्राजिष्णुभिर्यः परितो विराजते लसद्विमानाबलिभिर्महात्मनां विद्योतमानः प्रमदोत्तमाद्युभिः सविद्युदभ्रावलिभिर्यथा नभः श्रीर्यत्र रूपिण्युरुगायपादयोः करोति मानं बहुधा विभूतिभिः प्रेङ्खं श्रिताया कुसुमाकरानुगैर्विगीयमाना प्रियकर्म गायति ददर्श तत्राखिलसात्वतां पतिं श्रियः पतिं यज्ञपतिं जगत्पतिं सुनन्दनन्दप्रबलार्हणादिभिः स्वपार्षदमुख्यैः परिसेवितं विभुं भृत्यप्रसादाभिमुखं दृगासवं प्रसन्नहासारुणलोचनाननं किरीटिनं कुण्डलिनं चतुर्भुजं पीताम्बरं वक्षसि लक्षितं श्रिया अध्यर्हणीयासनमास्थितं परं वृतं चतुः षोडशपञ्चशक्तिभिः युक्तं भगैः स्वैरितरत्र चाध्रुवैः स्व एव धामन् रममाणमीश्वरं तद्दर्शनाह्लादपरिप्लुतान्तरो हृष्यत्तनुः प्रेमभराश्रुलोचनाननाम पादाम्बुज मस्य विश्वसृक् यत्पारमहंस्येन पथाधिगम्यते तं प्रीयमाणं समुपस्थितं तदा प्रजाविसर्गे निजशासनार्हणं बभाष ईषत्स्मितशोचिषा गिरा प्रियः प्रियं प्रीतमनाः करे स्पृशन् श्रीभगवानुवाच त्वयाहं तोषितः सम्यग् वेदगर्भशिश्रिक्षया चिरं भृतेन तपसा दुस्तोषः कूटयोगिनां वरं वरय भद्रन्ते वरेशं माभिवाञ्छितं ब्रह्मं श्रेयः परिश्रामः पुंसो मद्दर्शनावधिः मनीषितानुभावोऽयं मम लोकावलोकनं यदुपश्रुत्य रहसि चकर्थ परमं तपः प्रत्यादिष्टं मया तत्र त्वयि कर्म विमोहिते तपो मे हृदयं साक्षात् आत्माहं तपसो नघ सृजामि तपसैवेदं ग्रसामि तपसा पुनः विभर्मि तपसा विश्वं वीर्यं मे दुश्चरन् तपः ब्रह्मोवाच भगवन् सर्वभूतानाम् अध्यक्षोऽवस्थितो गुहां वेदह्य प्रतिरुद्धेन प्रज्ञानेन चिकीर्षितं तथापि नाथमानस्य नाथनाथय नाथितं परावरे यथा रूपे जानीयां ते त्वरूपिणः यथात्ममायायोगेन नानाशक्त्युपबृंहितं विलुम्पन् विसृजन् गृह्णन् बिभ्रदात्मानमात्मना क्रीडस्य मोहसङ्कल्प ऊर्णनाभिर्यथोर्णुते तथा तद्विषयां धेहि मनीषां मयि माधव भगवच्चक्षितमहं करवाणि ह्यतन्द्रितः नेहमानः प्रजासर्गं बध्येयं यदनुग्रहात् यावत् सखा सख्युरिवेशते कृतः प्रजाविसर्गे विभजामि भोजनम् अविक्लवस्ते परिकर्मणि स्थितो मामे समुन्नद्धमदो जमानिनः श्रीभगवानुवाच ज्ञानं परमगुह्यं मे यद्विज्ञानसमन्वितं सरहस्यं तदङ्गं च गृहाण गदितं मया
यावानहं यथा भावो यद्रूपगुणकर्मकः तथैव तत्त्वविज्ञानम् अस्तु ते मदनुग्रहात्। अहमेवासमेवाग्रे नान्यद्यत् सदसत्परम् पश्चादहं यदेतच्च यो वशिष्येत सोऽस्म्यहम्। ऋतेऽर्थं यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यादात्मनो मायाम् यथा भासो यथा तमः। यथा महान्ति भूतानि भूतेषु चावचेष्वनु प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम्। एतावदेव जिज्ञास्यम् तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्याम् यत् सर्वत्र सर्वदा। एतन्मतं समातिष्ठ परमेण समाधिना। भवान् कल्पविकल्पेषु न विमुह्यति कर्हि चेत्। श्रीशुक उवाच सम्प्रदिश्यैव मजनो जनानां परमेष्ठिनं पश्यतस्तस्य तद्रूपम् आत्मनोऽन्यरुणद्धरिः। अन्तर्हितेन्द्रियार्थाय हरये विहिताञ्जलिः। सर्वभूतमयो विश्वं ससर्जेदं सपूर्ववत्। प्रजापतिर्धर्मपतिरेकदा नियमान् यमान् भद्रं प्रजानामन्विच्छन्नातिष्ठत् स्वार्थकाम्यया। तं नारदप्रियतमो रिक्थादानामनुव्रतः शुश्रूषमाणशीलेन प्रश्रयेण दमेन च मायां विविदिशन् विष्णोर्मायेशस्य महामुनिः। महाभागवतो राजन् पितरं पर्यतोषयत् तुष्टं निशाम्य पितरं लोकानां प्रपितामहं। देवर्षिः परिपपृच्छ भवान् यन्मानुपृच्छति तस्मा इदं भागवतं पुराणं दशलक्षणं प्रोक्तं भगवता प्राह प्रीतः पुत्राय भूतकृत्। नारदः प्राह मुनये सरस्वत्यास्तटे नृपो ध्यायते ब्रह्म परमं व्यासायामित तेजसे। यदुताहं त्वया पृष्टो वैराजात् पुरुषादिदं यथासीत् तदुपाख्यास्ये प्रश्नानन्यांश्च कृत्स्नशः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे नवमोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। अथ दशमोऽध्यायः। श्रीशुक उवाच अत्र सर्गो विसर्गश्च स्थानं पोषणमूतयः मन्वन्तरेशानुकथा निरोधो मुक्तिराश्रयः। दशमस्य विशुद्ध्यर्थं नवानामिह लक्षणं वर्णयन्ति महात्मानः श्रुतेनार्थेन चाञ्जसा। भूतमात्रेन्द्रियधियां जन्मसर्ग उदाहृतः ब्रह्मणो गुणवैषम्याद्विसर्गः पौरुषः स्मृतः। स्थितिर्वैकुण्ठविजयः पोषणं तदनुग्रहः मन्वन्तराणि सद्धर्म ऊतयः कर्मवासनाः। अवतारानुचरितं हरेश्चास्यानुवर्तिनां सतामीशकथाः प्रोक्ता नानाख्यानोपबृंहिताः।
निरोधोऽस्यानुशयनम् आत्मनः सह शक्तिभिः मुक्तिर्हित्वान्यथा रूपं स्वरूपेण व्यवस्थितिः आभासश्च निरोधश्च यतश्चाध्यवसीयते स आश्रयः परं ब्रह्म परमात्मेति शब्द्यते योऽध्यात्मिकोऽयं पुरुषः सोऽसावेवाधिदैविकः यस्तत्रोभयविच्छेदः पुरुषो ह्याधिभौतिकः एकमेकतराभावे यदा नोपलभामहे त्रितयं तत्र यो वेद स आत्मा स्वाश्रयाश्रयः पुरुषोऽण्डं विनिर्भिद्य यदासौ स विनिर्गतः आत्मनो यन्मन्विच्छन्नपोस्राक्षीच्छुचिशुचिः तास्ववात्सीत् स्वसृष्टासु सहस्रपरिवत्सरान् तेन नारायणो नाम यदापः पुरुषोद्भवाः द्रव्यं कर्म च कालश्च स्वभावो जीव एव च यदनुग्रहतः सन्ति न सन्ति यदुपेक्षया एको नानात्ममन्विच्छन् योगतल्पात् समुत्थितः वीर्यं हिरण्मयं देवो मायया विसृजत्र्यथा अथ दैवमथाध्यात्ममधिभूतमिति प्रभुः यथैकं पौरुषं वीर्यं त्रिधा भिद्यत तच्छृणु अन्तःशरीर आकाशात् पुरुषस्य विचेष्टतः ओजस्सहो बलं जज्ञे ततः प्राणो महानसुः अनुप्राणन्ति यं प्राणाः प्राणन्तं सर्वजन्तुषु अपानन्तमपानन्ति नरदेवमिवानुगाः प्राणेन क्षिपताक्षुत्रड अन्तराजायते प्रभोः पिपासतो जक्षतश्च प्राङ्मुखं निरभिद्यत मुखतस्तालुनिर्भिन्नं जिह्वा तत्रोपजायते ततो नानारसो जज्ञे जिह्वयायोऽधिगम्यते विवक्षोर्मुखतो भूम्नो वह्निर्वाग्व्याहृतन्तयोः जले वै तस्य सुचरं निरोधः समजायत नासिके निरभिद्येतां दोधूयति नभस्वति तत्र वायुर्गन्धवहो घ्राणो नसी जिघृक्षतः यदात्मनिरालोकमात्मानं च दिदृक्षतः निर्भिन्ने यक्षिणी तस्य ज्योतिश्चक्षुर्गुणग्रहः बोध्यमानस्य ऋषिभिरात्मनस्तज्जिघृक्षतः कर्णौ च निर्भिद्येतां दिशश्रोत्रं गुणग्रहः वस्तुनो मृदुकाठिन्यलघुगुर्वोष्णशीततां जिघृक्षतस्त्वं निर्भिन्ना तस्यां रोममहीरुहाः तत्र चान्तर्बहिर्वातस्त्वचालब्धगुणो वृतः हस्तौ रुरुहतुस्तस्य नानाकर्म चिकीर्षया तयोस्तु बलविन्द्रश्च आदानमुभयाश्रयं गतिं जिगीषतः पादौ रुरुहाते भिकामिकां पद्भ्यां यज्ञस्वयं हव्यं कर्मभिः क्रियते नृभिः निरभिद्यति शिष्णो वै प्रजानन्दामृतारथिनः उपस्थ आसीत् कामानां प्रियं तदुभयाश्रयम् उत्सिसृक्षोर्धातुमलं निरभिद्यत वै गुदं ततः पायुस्ततो मित्र उत्सर्ग उभयाश्रयः आसिसृप्सोः पुरः पुर्यानाभिद्वारमपानतः तत्रापानस्ततो मृत्यु पृथक् त्वम् उभयाश्रयम् आदित्सोरन्नपानानामासन् कुक्षियन्त्रनाडयः नद्यः समुद्राश्च तयोस्तुष्टिः पुष्टिस्तदाश्रये निदिध्यासोरात्ममायां हृदयन्निरभिद्यत ततो मनस्ततश्चन्द्रः सङ्कल्पः काम एव च त्वक्चर्ममांसरुधिरमेदो मज्जास्थिधातवः भूम्यप्तेजोमयाः सप्तप्राणो व्योमाम्बुवायुभिः गुणात्मकानीन्द्रियाणि भूतादिप्रभवा गुणाः मनःसर्वविकारात्मा बुद्धिर्विज्ञानरूपिणी एतद्भगवतो रूपं स्थूलन्ते व्याहृतं मया मह्यादिभिश्चावरणैरष्टभिर्बहिरावृतम् अतः परं सूक्ष्मतमम् अव्यक्तं निर्विशेषणम् अनादिमध्यनिधनं नित्यं वाङ्मनसः परम् अमुनि भगवद्रूपे मया ते अनुवर्णिते उभे अपि न गृह्णन्ति माया सृष्टे विपश्चितः स वाच्यवाचकतया भगवान् ब्रह्मरूपधृक् नामरूपक्रिया धत्ते स कर्माकर्मकः परः प्रजापतीन् मनून् देवान् ऋषीन् पितृगणान् पृथक् सिद्धचारणगन्धर्वान् विद्याध्रासुरगुह्यकान् किन्नराप्सरसो नागान् सर्पान् किं पुरुषोरगान् मातृरक्षः पिशाचांश्च प्रेतभूतविनायकान् कूष्माण्डोन्मादवेतालान् यातुधानान् ग्रहानपि खगान् मृगान् पशून् वृक्षान् गिरीन्द्रिपसरीसृपान् द्विविधाश्चतुर्विधा येन्ये जलस्थलनभौकसः कुशला कुशला मिश्राः कर्मणां गतयस्त्विमाः सत्त्वं रजस्तम इति तिस्रः सुरनृनारकाः तत्राप्येकैकशो राजन् विद्यन्ते गतयस्त्रिधा यदैकैकतरोऽन्याभ्यां स्वभावो उपहन्यते स एवेदं जगद्धाता भगवान् धर्मरूपधृक् पुष्णाति स्थापयन् विश्वं तिर्यङ्नरसुरात्मभिः ततः कालाग्निरुद्रात्मा यत्सृष्टमिदमात्मनः सन्नियच्छति कालेन घनानीकमिवानिलः इत्थं भावेन कथितो भगवान् भगवत्तमः नेत्थं भावेन हि परं द्रष्टुमर्हन्ति सूरयः नास्य कर्मणि जन्मादौ परस्यान विधीयते कर्तृत्वप्रतिषेधार्थं माययारोपितं हि तत् अयन्तु ब्रह्मणः सविकल्प उदाहृतः विधिः साधारणो यत्र सर्गाः प्राकृतवैकृताः परिमाणञ्च कालस्य कल्पलक्षणविग्रहं यथा पुरस्ताद् व्याख्यास्ये पाद्मं कल्पमथो शृणु शौनक उवाच
यदाहनो भवान् सूत क्षत्ता भागवतोत्तमः चचार तीर्थानि भवस्त्यक्त्वा बन्धून् सुदुस्त्यजान् कुत्र कौशारवेस्तस्य संवादोऽध्यात्मसंश्रितः यद्वा स भगवांस्तस्मै पृष्टस्तत्त्वमुवाचः ब्रूहिणस्तदिदं सौम्य विदुरस्य विचेष्टितं बन्धुत्यागनिमित्तं च तथैवागतवान् पुनः सूत उवाच राज्ञा परीक्षिता पृष्टो यदवोचन् महामुनिः तद्वोभिधास्ये शृणुत राज्ञः प्रश्नानुसारतः राज्ञा परीक्षिता पृष्टो यदवोचन् महामुनिः तद्वोभिधास्ये शृणुत राज्ञः प्रश्नानुसारतः इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसाहस्र्यां पारमहंस्यां संहितायां द्वितीयस्कन्धे पुरुषसंस्थानवर्णनं नाम दशमोऽध्यायः इति द्वितीयस्कन्धः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमो भगवते वासुदेवाय। श्रीमद्भागवते तृतीयस्कन्धः अथ प्रथमोऽध्यायः। श्रीशुक उवाच एवमेतत्पुरा पृष्टो मैत्रेयो भगवान् किल क्षत्रावनं प्रविष्टेन त्यक्त्वा स्वगृहमृद्धिमत्। एवमेतत्पुरा पृष्टो मैत्रेयो भगवान् किल क्षत्रावनं प्रविष्टेन त्यक्त्वा स्वगृहमृद्धिमत्। यद्वा अयं मन्त्रकृद्वो भगवान् अखिलेश्वरः पौरवेन्द्रगृहं हित्वा प्रविवेशात्मसात्कृतं। राजोवाच कुत्र क्षत्तुर्भगवता मैत्रेयेणास संगमः कदा वा सह संवाद एतद्वर्णयनः प्रभो। न हि अल्पार्थोदयस्तस्य विदुरस्यामलात्मनः तस्मिन् वरीयसि प्रश्नः साधुवादोपबृंहितः। सूत उवाच स एव ऋषिवर्योऽयं पृष्टो राज्ञा परीक्षिता प्रत्याहतं सुबहुवित्प्रीतात्मा श्रूयतामिति। श्रीशुक उवाच यदा तु राजा स्वसुता न साधून् पुष्णन्न धर्मेण विनष्टदृष्टिः भ्रातुर्यविष्ठस्य सुतान् विबन्धून् प्रवेश्य लाक्षाभवने ददाह। यदा सभायां कुरु देवदेव्याः केशाभिमर्शं सुतकर्मगर्ह्यं न वारयामास नृपः स्नुषायाः स्वाश्रैर्हरन्त्याः कुचकुङ्कुमानि। द्यूते त्वधर्मेण जितस्य साधोः सत्यावलम्बस्य वनागतस्य न याचतोदात् समयेन दायं तमोजुषाणो यदजातशत्रोः। यदा च पार्थप्रहितः सभायां जगद्गुरुर्यानि जगाद कृष्णः न तानि पुंसाममृतायनानि राजोरुमेने क्षतपुण्यलेशः। यदोपहूतो भवनं प्रविष्टो मन्त्राय पृष्टः किल पूर्वजेन अथाह तन्मन्त्रदृशां वरीयान् यन्मन्त्रिणो वैदुरिकं वदन्ति। अजातशत्रोः प्रतियच्छदायं तितिक्षतो दुर्विषहन्तवागः सहानुजो यत्र वृकोदराहिः श्वसन् रुषाय त्वमलं बिभेषि। पार्थांस्तु देवो भगवान् मुकुन्दो गृहीतवान् सक्षिति देवदेवः आस्ते स्वपुर्यां यदुदेवदेवो विनिर्जिताशेषन्त्रिदेवदेवः। स एष दोषः पुरुषद्विडास्ते गृहान् प्रविष्टो यमपत्यमत्या। पुष्णासि कृष्णाद्विमुखो गतः श्रीस्त्यजाश्वशैवं कुलकौशलाय इत्यूचिवांस्तत्र सुयोधनेन प्रवृद्धकोपस्फुरिताधरेण। असत्कृतः सत्स्पृहणीयशीलः क्षत्ता सकरणानुजसौबलेन
क एनमत्रोपजुहाव जिह्वं दास्याः सुतं यद्बलिनैव पुष्टः तस्मिन् प्रतीपः परिकृत्य आस्ते निर्वास्यतामाशु पुराश्वसानः स इत्थमत्युल्बणकर्णबाणैर्भ्रातुः पुरोमरमसुताडितोऽपि स्वयं धनुर्द्वारि निधाय मायां गतव्यथो यादुरुमानयानः स निर्गतः कौरवपुण्यलब्धो गजाह्वयात्तीर्थपदः पदानि अन्वाक्रमत्पुण्यचिकीर्षयोर्व्यां स्वधिष्ठितो यानि सहस्रमूर्तिः पुरेषु पुण्योपवनाद्रिकुञ्जेष्वपङ्कतो येषु सरित्सरस्सु पुरेषु पुण्योपवनाद्रिकुञ्जेष्वपङ्कतो येषु सरित्सरस्सु अनन्तलिङ्गैः समलङ्कृतेषु चचारतीर्थायतनेष्वनन्यः गां पर्यटन्मेध्यविविक्तवृत्तिः सदा प्लुतोधशयनोऽवधूतः अलक्षितः स्वैरवधूतवेषो वृतानि चेरे हरितोषणानि इत्थं व्रजन् भारतमेव वर्षं कालेन यावत् गतवान् प्रभासं तावच्छशासक्षितिमेकचक्राम् एकातपत्रामजितेन पार्थ तत्राथ शुश्राव सुहृद्विनष्टिं वनं यथा वेणुजवह्निसंश्रयं संस्पर्धया दग्धमथानुशोचन् सरस्वतीं प्रत्यगियाय तूष्णीं तस्यां त्रितस्योषणसो मनोश्च पृथोरथाग्नेरसितस्य वायोः तीर्थं सुदासस्य गवां गुहस्य यच्छ्राद्धदेवस्य स आशिषेवे अन्यानि चेहद्विजदेवदेवैः कृतानि नानायतनानि विष्णोः प्रत्यङ्गमुख्याङ्कितवन्दिनानि यद्दर्शनात् कृष्णमनुस्मरन्ति ततस्त्वतिव्रज्य सुराष्ट्रमृद्धं सौवीरमत्स्यान् कुरुजाङ्गलांश्च कालेन तावद् यमुनामुपेत्य तत्रोद्धवं भागवतं ददर्श स वासुदेवानुचरं प्रशान्तं बृहस्पतेः प्राक्तनयं प्रतीतम् आलिङ्ग्यगाढं प्रणयेन भद्रं स्वानामपृच्छद्भगवत्प्रजानां कच्चित् पुराणौ पुरुषौ स्वनाभ्यपाद्मानुवृत्त्येह किलावतीर्णौ आसात उर्व्याः कुशलं विधाय कृतक्षणौ कुशलं शूरगेः कच्चित् कुरूणां परमस्सुरिन्नो भामस्स आस्ते सुखमङ्गशौरिः यो वै स्वश्रीणां पितृवद्ददा वरान् वदान्यो वरतर्पणेन कच्चिद्वरूथाधिपतिर्यदूनां प्रद्युम्न आस्ते सुखमङ्गवीरः यं रुक्मिणी भगवतोऽभिलेभे आराध्य विप्रान् स्मरमादिसर्गे कच्चित् सुखं सात्वतवृष्णिभोज दाशार्हकाणामधिपस्स आस्ते यमभ्यषिञ्चच्छतपत्रनेत्रो नृपासनाशां परिहृत्य दूरात् कच्चिद्धरेः सौम्यसुतः सदृक्ष आस्ते ग्रणीरथिनां साधुसाम्बः असूतयं जाम्बवती वृताढ्या देवं गुहं योऽम्बिकया धृतोऽग्रे क्षेमं स कच्चित् युयुधान आस्ते यः फाल्गुनाल्लब्धधनुरहस्यः लेभेञ्जसाधोक्षज सेवयैव गतिं तदीयां यतिभिर्दुरापां कच्चिद्बुधः स्वस्त्यनिमीव आस्ते श्वफल्कपुत्रो भगवत्प्रपन्नः यः कृष्णपादाङ्कितमार्गपान् सुष्वचेष्टतप्रेम विभिन्नधैर्यः कच्चिच्छिवं देवकभोजपुत्र्या विष्णुप्रजाया एव देवमातुः या वै स्वगर्भेण दधार देवं त्रयी यथा यज्ञवितानमर्थम् अपि स्विदास्ते भगवान् सुखन्नो यस्सात्वतां कामदुघो निरुद्धः यमामनन्ति स्म शब्दयोनिं मनोमयं सप्ततुरीयतत्त्वम् अपि स्विदन्ये च निजात्मदैव मनन्यवृत्त्या समनुव्रताये हृदीकसत्यात्मजिचारो देष्ण गदादय स्वस्ति चरन्ति सौम्य अपि स्वदोर्भ्यां विजयाच्युताभ्यां धर्मेण धर्मः परिपाति सेतुं दुर्योधनोतप्यत यत्सभायां साम्राज्यलक्ष्म्या विजयानवृत्त्या किं वा कृताघेष्वगमत्यमर्षि भीमो हि वद्दीर्घतमं व्यमुञ्चत् यस्याङ्घ्रिपातं रणभूर्णसेः मार्गं गदायाश्चरतो विचित्रं कच्चिद्यशोधा रथयूथपान् गाण्डीवधन्वोपरतारिरास्ते अलक्षितो यच्छरकूटगूढो मायाकिरातो गिरिशस्तुतोष यमावुतस्वित्तनयो वृथायाः पार्थैर्वृतौ पक्ष्मभिरक्षिणीव रेमात उद्दाय मृधे स्वरिक्थं परात् सुपर्णाविव वज्रिवक्त्रात् अहो पृथापि ध्रियतेर्भकार्थे राजर्षिवर्येण विनापि तेन यस्त्वेकवीरोधिरथो विजिज्ञे धनुर्द्वितीयः ककुभश्च तस्रः सौम्यानुशोचे तमधः पतन्तं भ्रात्रे परेताय विदुद्रुहेयः निर्यापितो येन सुहृत्स्वपुर्या अहं स्वपुत्रान् समनुव्रतेन सोऽहं हरेर्मर्त्यविडम्बनेन दृशो नृणां चालयतो विधातुः नान्योपलक्ष्यः पदवीं प्रसादाच्चरामि पश्यन् गतविस्मयोऽत्र नूनं नृपाणां त्रिमदोत्पथानां महीं मुहुश्चालयतां च मूभिः वधात् प्रपन्नार्तिजिहीर्षयेषोऽप्युपेक्षताघं भगवान् कुरूणाम् अजस्य जन्मोत्पतनाशनाय कर्माण्यकर्तुर्ग्रहणाय पुंसां नन्वन्यथा
नन्वन्यथा कोर्हति देहयोगं परो गुणानामुतकर्मतन्त्रं तस्य प्रपन्नाखिललोकपानाम् अवस्थितानामनुशासने स्वे अर्थाय जातस्य यदुष्वजस्य वार्तां सखे कीर्तयतीर्थकीर्तेः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धवसंवादे प्रथमोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। अथ द्वितीयोऽध्यायः। श्रीशुक उवाच इति भागवतः पृष्टः क्षत्रावार्तां प्रियाश्रयां प्रतिवक्तुं न चोत्सेह औत्कण्ठ्यात् स्मारितेश्वरः यः पञ्चहायनो मात्रा प्रातराशाय याचितः तन्नैच्छदरचयन्यस्य सपर्यां बाललीलया स कथं सेवया तस्य कालेन जलसङ्गतः पृष्टो वार्तां प्रतिब्रूयाद् भर्तुः पादावनुस्मरन् स मुहूर्तमभूत् तूष्णीं कृष्णाङ्घ्रिसुधया भृशं तीव्रेण भक्तियोगेन निमग्नः साधु निर्वृतः पुलकोद्भिन्न सर्वाङ्गो मञ्चन्मीलदृशा शुचः पूर्णार्थो लक्षितस्तेन स्नेहप्रसरसम्प्लुतः शनकैर्भगवल्लोकान् नृलोकं पुनरागतः विमृज्यनेत्रे विदुरं प्रत्याहोद्धव उत्स्मयन् उद्धव उवाच कृष्णद्यमणिनिं लोचे गीर्णेष्वजगरेणः किन्नुनः कुशलं ब्रूयां गतश्रीषु गृहेष्वहं दुर्भगो बत लोकोऽयं यदवो नितरामपि ये संवसन्तो न विदुर्हरिं मीना इवोडुपम् इङ्गितज्ञाः पुरप्रौढा एकारामाश्च सात्वताः सात्वतां ऋषभं सर्वे भूता वासममं सत देवस्य मायया स्पृष्टा ये चान्यत सदाश्रिताः भ्राम्यते धीर्न तद्वाक्यैरात्मन्युक्तात्मनोहरौ प्रदर्शयातप्ततपसाम् अवितृप्तदृशां नृणाम् आदायान्तरधाद्यस्तु स्वबिम्बं लोकलोचनम् यन्मर्थ्यलीलौपैकं स्वयोगमायाबलं दर्शयता गृहीतं विस्मापनं स्वस्य च सौभगर्धेः परं पदं भूषणभूषणाङ्गं यद्धर्मसूनोर्वतराजसूये निरीक्ष्य दृक्स्वस्त्ययनन्त्रिलोकः कार्त्स्न्येन चाद्येह गतं विधातुरर्वाक्सृतौ कौशलमित्यमन्यत यस्यानुरागप्लुतः सरासलीलावलोकप्रतिलब्धमानाः व्रजस्त्रयो दृग्भिरनुप्रवृत्तधियोवतस्थुः किल कृत्यशेषाः स्वशान्तरूपेष्वितरैः स्वरूपैरभ्यर्द्यमानेष्वनुकम्पितात्मा परावरेशो महदंशयुक्तो ह्यजोऽपि जातो भगवान् यथाग्निः मां खेदयत्येतदजस्य जन्म विडम्बनं यद्वसुदेवगेः व्रजे च वासोरिभयादिव स्वयं पुराद्यवात्सीद्यदनन्तवीर्यः दुनोति चेतः स्मरतो ममैतद् यदाह पादावभिवन्द्य पित्रोः ताताम्बकंसादुरुशङ्कितानां प्रसीदतं नो कृतनिष्कृतीनां को वा अमुष्याङ्घ्रिसरोजरेणुं विस्मर्तुमीशीतपुमान् विजिघ्रन् यो विस्फुरद्भ्रूविटपेन भूमेर्भारं कृतान्तेन तिरश्चकार दृष्टा भवद्भिर्ननुराजसूये चैद्यस्य कृष्णं द्विषतोऽपि सिद्धिः यां योगिनः संस्पृहयन्ति सम्यक् योगेन कस्तद्विरहं सहेत तथैव चान्ये नरलोकवीरा य आहवे कृष्णमुखारविन्दं नेत्रैः पिबन्तो नयनाभिरामं पार्थास्त्रपूताः पदमापुरस्य स्वयं त्वसाम्यातिशयस्त्रियधीशः स्वाराज्यलक्ष्म्याप्तसमस्तकामः बलिं हरद्भिश्चिरलोकपालैः किरीटकोट्येडितपादपीठः तत्तस्य कैङ्कर्यमलम्भृतान्नो विग्लापयत्यङ्गयदुग्रसेनं तिष्ठन्निषण्णं परमेष्ठिधिष्ण्ये न्यबोधयद्देवनिधारयेति अहो बकीयं स्तनकालकूटं जिघांसयापाय यदप्यसाध्वी लेभे गतिं
धात्र्युचितां ततोऽन्यं कं वा दयालुं शरणं व्रजेम। मन्ये सुरान् भागवतांस्त्र्यधीशे संरम्भमार्गाभिनिविष्टचित्तान् ये संयुगे चक्षततार्क्ष्यपुत्रम् अंसे सुनाभायुधमापतन्तम्। वसुदेवस्य देवक्यां जातो भोजेन्द्रबन्धने चिकीर्षुर्भगवानस्याः शमजेनाभियाचितः। ततो नन्दव्रजमितः पित्रा कंसाद्विभिव्यता एकादशसमास्तत्र गूढारचिः सबलो वसत्। परीतो वत्सपैर्वत्सांश्चारयन् विहरद्विभुः यमुनोपवने कूजद्विजसङ्कुलितां घ्रिपे कौमारीं दर्शयंश्चेष्टां प्रेक्षणीयां व्रजौकसां रुदन्यवहसन्मुग्धबालसिंहावलोकनः। स एव गोधनं लक्ष्म्या निकेतं सितगोवृषं चारयन्ननुगान् गोपान् रणदवेणुरनीरमत्। प्रयुक्तान् भोजराजेन माजिनः कामरूपिणः लीलया विनुदत्तांस्तान् बालः क्रीडनकानिव विपन्नान् विषपानेन निगृह्य भुजगाधिपम् उत्थाप्यापाययद्गावस्तत्तोऽयं प्रकृतिस्थितम् अयाजयत् गोसवेन गोपराजं द्विजोत्तमैः वित्तस्य चोरुभारस्य चिकीर्षन् सद्व्ययं विभु। वर्षतीन्द्रे व्रजः कूपाद् भग्नमानेति विह्वलः गोत्रलीलातपत्रेण त्रातो भद्रानुगृह्णता। शरच्छशिखरैर्मृष्टं मानयन् रजनीमुखं गायन् कल्पदं रेमे स्त्रीणां मण्डलमण्डनः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धवसंवादे द्वितीयोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकी नंदनाय च नंदगोपकुमाराय गोविन्दाय नमो नमः। अथ तृतीयोऽध्यायः। उद्धव उवाच ततः स आगत्य पुरं स्वपित्रोश्चिकीर्षया शम्बलदेव संयुतः निपात्य तुङ्गाद् रिपुयूथनाथं हतं व्यकर्षद्व्यसुमोजसोर्व्यां सान्दीपनेः सकृत्प्रोक्तं ब्रह्मादित्य सविस्तरं तस्मै प्रादाद् वरं पुत्रं वृतं पञ्चजनोदरात् समाहुता भीष्मककन्ययाये श्रियस्सवर्णेन बभूष जैषां गान्धर्ववृत्यामिषतां स्वभागं जह्रे पदं मूर्धनि दधत्सु पर्णः ककुद्मतो विद्धनसोदमित्वा स्वयंवरेणाग्नजितीमवाह तद्भग्नमानानपि गृध्यतो ज्ञाञ्जघने क्षतः शस्त्रभृतस्वशस्त्रैः प्रियं प्रभुर्ग्राम्य इव प्रियाया विधित्सुरारछद्युतरुं यदर्थे वज्रयाद्रवत्तं सगलोरुषान्धः क्रीडा मृगो नूनमयं वधूनाम् सुतं मृधेघं वपुषा ग्रसन्तं दृष्ट्वा सुनाभुन्मथितं धरित्र्या आमन्त्रितस्तत्तनयाय शेषं दत्त्वा तदन्तः पुरमाविवेश। तत्राहृतास्तानरदेवकन्याः कुजेन दृष्ट्वा हरिमार्तबन्धुम् उत्थाय सद्यो जगृहुप्रहर्ष व्रीडानुरागप्रहितावलोकैः आसां मुहूर्त एकस्मिन्नानागारेषु योषितां सविधं जगृहे पाणिननुरूपस्वमायया तास्वपत्यान्यजनयत् आत्मतुल्यानि सर्वतः एकैकस्यां दश दश प्रकृतेर्विबुभूषया कालमागतशाल्वादीननेकैरुन्धतः पुरम् अजीघनत्स्वयं दिव्यं स्वपुंसां तेज आदिशत् शम्बरं द्विविधं बाणं मुरं बल्बलमेव च अन्याश्च दन्तवक्त्रादीनवधीत् कांश्च घातयत् अथ ते भ्रातृपुत्राणां पक्षयोः पतितान् नृपान् चचालभूः कुरुक्षेत्रं येषामापततां बलैः सकर्णदुःशासनसौबलानां कुमन्त्रपाकेन हृतश्रियायुषं सुयोधनं सानुचरं शयानं भग्नोरुमुरव्यां ननन्द पश्यन् कियान् भुवोऽयं क्षपितोरुभारो यद्रोणभीष्मार्जुनभीममूलैः
ज्येष्ठादशाक्षौहिणिकोमदंशैरास्ते बलं दुर्विषहं यदूनां मिथो यदेषां भविता विवादो मध्वामदातां प्रविलोचनानां नैषां वधोपाय इयानतोऽन्यो मय्युद्यतेऽन्तर्दहते स्वयं स्म एवं सञ्चिन्त्य भगवान् स्वराज्ये स्थाप्य धर्मजं नन्दयामास स्वर्धः साधूनां प्रथमदर्शयन् उत्तरायां धृतः पूरोर्वंशः साध्वभिमन्युना स वै द्रोण्यस्त्रसञ्छन्नः पुनर्भगवता धृतः अयाजयद्धर्मसुतम् अश्वमेधैस्त्रिभिर्विभुः सोऽपि क्ष्मामनुजैरक्षन् रेमे कृष्णमनुव्रतः भगवानपि विश्वात्मा लोकवेदपथानुगः कामान् सशेवे द्वारवत्यामसक्तः साङ्ख्यमास्थितः स्निग्धस्मितावलोकेन वाचा पीयूषकल्पया चरित्रेणानवद्येन श्रीनिकेतेन चात्मना इमं लोकम् अमुं चैव रमयन् सुतरां यदून् रेमे क्षणदया दत्तक्षणस्त्रीक्षणसौहृदः तश्चैवं रममाणश्च संवत्सरगणान् बहून् गृहमेधेषु योगेषु विरागः समजायत दैवाधीनेषु कामेषु दैवाधीनस्वयं पुमान् को विस्रम्भेत योगेन योगेश्वरमनुव्रतः पुर्यां कदाचित् क्रीडद्भिर्यद्भोजकुमारकैः कोऽपि तामनियश्ये पुरभगवन्मतकोविदाः ततः कतिपयैर्मासैर्वृष्णिभोजान्धकादयः अयुः प्रभासं संहृष्टा रथैर्देव विमोहिताः तत्र स्नात्वापि त्रीन् देवान् ऋषींश्चैव तदम्भसा तर्पयित्वाथ विप्रेभ्यो गावो बहुगुणा ददुः हिरण्यं रजतं शय्यां वासांशयनकम्बलान् यानं रथानिभान् कन्यां धरां वृत्तिकरीमपि अन्नं चोरुरसं तेभ्यो दत्त्वा भगवदर्पणं वो विप्रार्था सवः शूराः प्रणेमुर्भुवि मूर्धभिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धवसंवादे तृतीयोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। अथ चतुर्थोऽध्याय उद्धव उवाच अथ ते तदनुज्ञाता भुक्त्वा पीत्वा च वारुणीं तया बिभ्रंशितज्ञानादुरुक्तैर्मर्मपस्पृशुः तेषां मैरेयदोषेण विषमीकृतचेतसां निम्लोचतिरिवासीद्वेडूनामिव मर्दनं भगवान् स्वात्ममायाया गतिं तामवलोक्य सः सरस्वतीमुपस्पृश्य वृक्षमूलमुपाविशत् अहञ्चोक्तो भगवता प्रपन्नार्तिहरेणः बदरीं त्वं प्रयाहीति स्वकुलं सञ्जिहीर्षुणा अथापि तदभिप्रेतं जानन्नहमरिन्दम पृष्ठतोऽन्वगमं भर्तुपादविश्लेषणाक्षमः अद्राक्षमेकमासीनं विचिन्वन्दयितं पतिं श्रीनिकेतं सरस्वत्यां कृतकेतमकेतनं श्यामावदातं विरजं प्रशान्तारुणलोचनं दोर्भिश्चतुर्भिर्विदितं पीतकौशाम्बरेण च वाम ऊरावधिश्च दक्षिणाङ्घ्रिसरोरुहम् अपाश्रितार्भकाश्वत्थमकृशं त्यक्तपिप्पलं तस्मिन् महाभागवतो द्वैपायनो सुहृत्सखा लोकाननुचरन् सिद्ध आससाद यदृच्छया तस्यानुरक्तस्य मरेर्मुकुन्दः प्रमोदभावानतकन्धरस्य आश्रणवतो मामनुरागहास समीक्षया विश्रमयन्नुवाच। श्रीभगवानुवाच वेदाहमन्तरमनसीप्सितं ते ददामि यत्तद्दुरवापमन्यैः सत्रे पुरा विश्वसृजां वसूनां मत्सिद्धिकामेन वसो त्वयेष्टः स एष साधौ चरमो भवानामासादितस्ते मदनुग्रहो यत् यन्मान्द्रलोकान् रहोत्सृजन्तं दिष्ट्या ददृश्वान् विशदानुवृत्त्या पुरा मया प्रोक्तमजायनाभ्ये पद्मे निषण्णाय ममादिसर्गे ज्ञानं परं मन्महिमावभासं यत्सूरयो भागवतं वदन्ति इत्यादृतोक्तः परमस्य पुंस प्रतिक्षणानुग्रहभाजनोऽहं स्नेहोत्थरो मास्खलिताक्षरस्तं मञ्चञ्छुचः प्राञ्जलिपराबभाषे कोन्वीशते पादसरोजभाजां सुदुर्लभोरुथेषु चतुर्ष्वपीह तथापि नाहं प्रव्रीडोमि भूमन् भवत्पदाम्भोजनसेवनोत्सुकः कर्माण्यनीहस्य भवो भवस्य ते दुर्गाश्रयोथारिभयात् पलायनं कालात्मनो यत्र मदायुताश्रयः स्वात्मन् रतेः खिद्यति धीरविदाम्यः मन्त्रेषु मां वा उपहूय यत्त्वम् अकुण्ठिताखण्डसदात्मबोधः पृच्छेः प्रभो मुग्ध इवाप्रमत्तस्तन्नो मनो मोहयतीव देवो ज्ञानं परं स्वात्मरः प्रकाशं प्रोवाच कस्मै भगवान् समग्रम् अपि क्षमं नो ग्रहणाय भरतर्वदाञ्जसा यद्वृजिनन्तरेमो इत्यावेदितहारदाय मह्यं स भगवान् परः आदिदेशारविन्दाक्ष आत्मनः परमां स्थितिं स एव माराधितपादतीर्थादधीत तत्त्वात्मविबोधमार्गः प्रणम्य
प्रणम्य परिवृत्य देवम् इहागतोऽहं विरहातुरात्मा सोऽहं तद्दर्शनाह्लादवियोगार्तयुतः प्रभो गमिष्ये दयितं तस्य बदरयाश्रममण्डलं यत्र नारायणो देवो नरश्च भगवान् ऋषिः मृदुतीव्रं तपो दीर्घं ते पाते लोकभावनौ श्रीशुक उवाच इत्युद्धवादुपाकर्ण्य सुहृदां दुस्सहं वधं ज्ञानेनाशमयत् क्षत्ता शोकमुत्पतितं बुधः सतं महाभागवतं व्रजन्तं कौरवर्षभः विश्रम्भादभ्यदत्तेदं मुख्यं कृष्णपरिग्रहे विदुर उवाच ज्ञानं परं स्वात्मरहः प्रकाशम् यदाह योगेश्वर ईश्वरस्ते वक्तुं भवान्नोर्हति यद्धि विष्णोर्भृत्याः स्वभृत्यार्थकृतश्चरन्ति उद्धव उवाच ननु ते तत्त्वसम्राध्य ऋषिः कौशारवोऽन्तिमे साक्षात् भगवतादिष्टो मर्त्यलोकं जिहासता श्रीशुक उवाच इति सह विदुरेण विश्वमूर्तेः गुणकथया सुधया प्लावितोरुतापः क्षणमिव पुलिने यमस्वसुस्तां समुषित औपगविर्निशां ततो गात्राजुवाच निधनमुपगतेषु वृष्णिभोजे यूथपेषु मुख्यः स तु कथमवशिष्ट उद्धवो यत् हरिरपि तत्यज आकृतिं प्रियधीशः श्रीशुक उवाच ब्रह्मशापापदेशेन कालेनामोघवाञ्छितः संहत्य स्वकुलं नूनं त्यक्षन् देहमचिन्तयत् संहृत्य स्वकुलं नूनं त्यक्षन् देहमचिन्तयत् अस्माल्लोकादुपरते मयि ज्ञानं मदाश्रयम् अर्हत्युद्धव एवाद्भासं प्रत्यात्मवतां वरः नोद्धवोऽन्वपि मन्यूनो यद्गुणैर्नारदितः प्रभु अतो मद्वयुनं लोकं ग्राहयन्निह तिष्ठतु एवं त्रिलोकगुरुणा सन्दिष्टः शब्दयोनिना बदर्याश्रममासाद्य हरिमीजे समाधिना विदुरोऽप्युद्धवाच्छ्रुत्वा कृष्णस्य परमात्मना क्रीडयोपात्तदेहस्य कर्माणि श्लाघितानि च देहन्यासं च तस्यैवं धीराणां धैर्यवर्धनम् अन्येषां दुष्करतरं पशूनां विक्लवात्मनाम् आत्मानं च कुरु श्रेष्ठ कृष्णेन मनसेक्षितं ध्यायन् गते भागवते रुरोद प्रेम विह्वलः कालिन्द्याः कतिभिः सिद्ध अहोभिर्भरतर्षभ कालिन्द्याः कतिभिः सिद्ध अहोभिर्भरतर्षभः प्रापद्यत स्वसरितं यत्र मित्रासुतो मुनिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धवसंवादे चतुर्थोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। अथ पञ्चमोऽध्यायः। श्रीशुक उवाच द्वारिद्युनद्या ऋषभः कुरूणां मैत्रेयमासीनमगाधबोधम् क्षत्तोपसृत्याच्युतभावशुद्धः पप्रच्छ सौशील्यगुणाभितृप्तः। विदुर उवाच सुखाय कर्माणि करोति लोको
न तैः सुखं वान्यदुपारमं वा विन्देत भूयस्तत एव दुःखं यदत्र युक्तं भगवान् वदेन्नः जनस्य कृष्णाद्विमुखस्य दैवादधर्मशीलस्य सुदुःखितस्य अनुग्रहायेह चरन्ति नूनं भूतानि भव्यानि जनार्दनस्य तत्साधुवर्यादिशवर्त्मषन्नः संराधितो भगवान् येन पुंसां हृदि स्थितो यच्छति भक्तिपूते ज्ञानं स तत्त्वाधिगमं पुराणं करोति कर्माणि कृतावतारो यान्यात्मतन्त्रो भगवान् स्त्रियधीशः यथा ससरजाग्र इदं निरीह संस्थाप्य वृत्तिं जगतो विधत्ते यथा पुनस्वेख इदं निवेश्य शेते गुहायां स निवृत्तवृत्तिः योगेश्वराधीश्वर एक एतद् अनुप्रविष्टो बहुधा यथासीत् क्रीडन् विधत्ते द्विजगोसुराणां क्षेमाय कर्माण्यवतारभेदैः मनो न तृप्यत्यपि शृण्वतां नः सुश्लोकमौलेश्चरितामृतानि यैस्तत्त्वभेदैरधिलोकनाथो लोकान् सह लोकपालान् अचीक्लिरिपद्यत्र हि सर्वसत्त्वनिकायभेदोऽधिकृतः प्रतीतः येन प्रजानामत आत्मकर्मरूपाभिधानां च भिदां व्यधत्त नारायणो विश्वसृडात्मयो नीरेतच्च नो वर्णय विप्रवर्य परावरेषां भगवन्व्रतानि श्रुतानि मे व्यासमुखादभीक्ष्णम् अतृप्नमक्षुल्लसुखावहानां तेषामृते कृष्णकथामृतौघात् कस्तृप्नुयात् तीर्थपदोभिधानात् सत्रेषु वस्सूरिभिरीड्यमानात् यः कर्णनाडीं पुरुषस्य यातो भवप्रदां गेहरतिं चिनत्ति मुनिर्विवक्षुर्भगवद्गुणानां सखापि ते भारतमाह कृष्णः यस्मिन् नृणां ग्राम्यसुखानुवादैर्मतिर्गृहीता नो हरेः कथायां सा श्रद्धानस्य विवर्धमाना विरक्तिमन्यत्र करोति पुंसः हरेः पदानुस्मृतिनिर्वृतस्य समस्तदुःखात्ययमाशु धत्ते ताञ्छोच्य शोच्यानविदो न शोचे हरेः कथायां विमुखा नघेन क्षिणोति देवो निमिषस्तु येषामायुर्वृथा वादगतिस्मृतीनां तदस्य कौशारवशर्मदातुर्हरेः कथामेव कथासु सारम् उद्धृत्य पुष्पेभ्य इवार्तबन्धो शिवाय नः कीर्तय तीर्थकीर्तेः सविश्वजन्मस्थितिसंयमार्थे कृतावतारः प्रगृहीतशक्तिः चकार कर्माण्यतिपूरुषाणि यानीश्वरः कीर्तयतानि मह्यं श्रीशुक उवाच स एवं भगवान् पृष्टः क्षत्रा कौशारविर्मुनिः पुंसां निश्चयसार्थाय तमाहो बहुमानयन् मैत्रेय उवाच साधु पृष्टं त्वया साधो लोकान् साध्वन् गृह्णता कीर्तिं वितन्वता लोके आत्मनोधोक्षयात्मनः नैतच्चित्रं त्वयेक्षत्तरबादरायण वीर्यजे गृहीतोऽनन्यभावेन यत्त्वया हरिरीश्वर माण्डव्यशापात् भगवान् प्रजासंयमनो यमः प्रातुः क्षेत्रे भुजिष्यायां जातः सत्यवती सुतात् भवान् भगवतो नित्यं सम्मतः सानुगस्य च यस्य ज्ञानोपदेशाय मादिशद्भगवान् व्रजन् अथ ते भगवल्लीला योगमायोपबृंहिताः विश्वस्थितिर्भवान्ता वर्णयाम्यनुपूर्वशः भगवानेक आसेदमग्र आत्मात्मनां विभुः आत्मेच्छानुगतावात्मा नानामत्युपलक्षणः स वा एष तदा दृष्टा नापश्यदृश्यमेकराट् मेने सन्तमिवात्मानं सुप्तशक्तिरसुप्तदृक् सा वा एतस्य सन्द्रष्टुः शक्तिः सदसदात्मिका माया नाम महाभागो येदं निर्ममे विभु कालवृत्त्या तु मायायां गुणमय्यामधोक्षजः पुरुषेणात्मभूतेन वीर्यमाधत्त वीर्यवान् ततो भवन्महत्तत्त्वमव्यक्तात् कालचोदितात् विज्ञानात्मात्मदेहस्थं विश्वं व्यञ्जनस्तमोनुदः सोऽप्यंशगुणकालात्मा भगवद्दृष्टिगोचरः आत्मानं व्यकरोदात्मा विश्वस्यास्य सिसृक्षया महत्तत्त्वाद्विकुर्वाणादहं तत्त्वं व्यजायत कार्यकारणकर्त्रात्मा भूतेन्द्रियमनोमयः वैकारिकस्तैजसश्च तामसश्चेत्यहं त्रिधा अहं तत्त्वाद्विकुर्वाणान् मनो वैकारिकादभूत् वैकारिकाश्च ये देवा अर्थाभिव्यञ्जनं यतः तैजसारीन्द्रियाण्येव ज्ञानकर्ममयानि च तामसो भूतसूक्ष्मादर्यतः खं लिङ्गमात्मनः कालमायांशयोगेन भगवद्वीक्षितन्नभसोऽनुसृतं स्पर्शम् विकुर्वन्निर्ममेनिलम् अनिलोऽपि विकुर्वाणो नभसोरुबलान्वितः ससर्जरूपतन्मात्रं ज्योतिर्लोकस्य लोचनम् अनिलेनान्वितं ज्योतिर्विकुर्वत्परवीक्षितम् आधत्ताम्भोरसमयं कालमायांशयोगतः ज्योतिषाम्भोनुसंसृष्टं विकुर्वद्ब्रह्मवीक्षितं महीं गन्धगुणामाधात् कालमायांशयोगतः भूतानां नव आदीनां यद्यद्भव्यावरावरं येषां प्राणसंसर्गाद् यथासङ्ख्यं गुणान् विदुः एते देवाः कलाविष्णोः कालमायांशलिङ्गिनः नानात्वात् स्वक्रियानीशाः प्रोचुः प्राञ्जलयो विभुम् देवाऊचुः नमामते देवपदारविन्दम्
प्रपन्नतापोपशमातपत्रम् यन्मूलकेतायतयोऽञ्जसोरु संसारदुःखं बहिरुत्क्षिपन्ति धातर्यदस्मिन् भव ईश जीवास्तापत्रयेणोपहतान् शर्म आत्मल्लभन्ते भगवंस्तवाङ्घ्रि छायां सविद्या मत आश्रयेम मार्गन्ते यत्ते मुखपद्मनीलैः छन्दः सुपर्णैर्ऋषयो विविक्ते यस्याघमर्षोदसरिद्वरायाः पदं पदं तीर्थपदः प्रपन्नाः यच्छ्रद्धया श्रुतवत्या च भक्त्या संमृज्यमाने हृदये वधाय ज्ञानेन वैराग्यबलेन धीरा व्रजेम तत्तेऽङ्घ्रिसरोजपीठम् विश्वस्य जन्मस्थितिसंयमार्थे कृतावतारस्य पदाम्बुजं ते व्रजेम सर्वे शरणं यदीश स्मृतं प्रयच्छत्यभयं स्वपुंसां यत्सानुबन्धे सति देहगेहे ममाहमित्यूढदुराग्रहाणां पुंसां सुदूरं वसतोऽपि पुर्यां भजेम तत्ते भगवन्पदाब्जं तान् वैह्यसद्वृत्तिभिरक्षिभिर्ये पराहृतान्तर्मनसः परेश अथो न पश्यन्त्युरुगाय नूनं ये ते पदन्यासविलासलक्ष्म्याः पानेन ते देवकथासुधायाः प्रवृद्धभक्त्या विशदाशया ये वैराग्यसारं प्रतिलभ्य बोधं यथाञ्जसान्वीयुरकुण्ठधिषण्यं तथा परे चात्मसमाधियोग बलेन जित्वा प्रकृतिं बलिष्ठां त्वामेव धीराः पुरुषं विशन्ति तेषां श्रमः स्यान्न तु सेवया ते तत्ते वयं लोकस्य सृक्षयाद्य त्वयानुसृष्टास्त्रिभिरात्मभिः स्म सर्वे वियुक्ताः स्वविहारतन्त्रं न शक्नुमस्तत्प्रतिहर्तवेते यावद् बलिं ते जहरामकाले यथा वयं चान्नमदाम यत्र यथोभयेषां त इमे हि लोका बलिं हरन्तोन्नमदन्त्यनूहाः त्वं नः सुराणामसि सान्वयानां कूटस्थ आद्यः पुरुषः पुराणः त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेजः ततो वयं सत्प्रमुखाय दर्थे बभूविमात्मन् करवाम किं ते त्वं नः स्वचक्षुः परिदेहि शक्त्या देवक्रियार्थे यदनुग्रहाणाम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे पंचमोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। सभी विद्वान महानुभावों से मेरा निवेदन है, पाठ में निष्ठा नहीं है लोगों की, बड़े